त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्योर्मुक्षयेमामृतात्। ॐ
सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे
सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे
सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्येमामृतात्। ॐ त्र्यम्बकं यजामहे
सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे
सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिः वर्धनम् उर्वारुकमिव वन्दना मृत्यो मोक्ष्ये मामृतात्।